यथा स्वप्ने राम रक्षामि मां तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां विरामसकलापदाम् अभिराम श्रीलोकानां राम श्रीमान्सनप्रभो सुकुमारो महाबलौ पुण्डरीकविशालाक्षु चीरकृष्णाजिनम्भरो फलमूलाशिनोन्दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथस्वैतो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वदनुष्मतां रक्षकुलो रघोत्तमो अत्तसज्जाद याशुघनिषङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणुधरयुवा गच्छन् मनोरथोऽस्माकं रामः स लक्ष्मणः